ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनन्ये वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये ओं नमः शिवाय। ओम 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 श्रीगुरुभ्यो नमः। मुगिलचल्लवेणुगोपालदत्तात्रेय स्वामिने नमः। ओम शां हम जं ऐं ओं ह्रौं धूं त्रं गणं ओं नमः शिवाय वेणुदत्तात्रेय नमः। ओम ऐं ग्रौं ग्लौं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः। ओं ह्रीं ह्रौं ह्रीं ह्रौं विष्णुशक्तये नमः। ओम गं गं गणपतये नमः। ओम गं गणपतये नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ओम श्रीं ओम गं गणपतये नमः। गणेशोत्तर तापिन्युपनिषत् अथ चतुर्थोपनिषत् प्रारंभः। ओम गं गणपतये नमः। ओम गणेशो वै सदजायत तद्वै परं ब्रह्म तद्विदाप्नोति परं तदेशाभ्युक्ता यदनादिभूतं यदनन्तरूपं अद्विज्ञानरूपं अद्देवाः सर्वे ब्रह्मज्येष्ठमुपासते न वै कार्यं करणं न तत्समश्चादिकश्च दृश्यः सूर्योऽस्माद्भेत उदेति वातोऽस्माद्भेतः पवते अग्निर्वै भेतस्तिष्ठति तच्चित् स्वरूपं निर्विकारमद्वैतं च तन्मायाश बलमजनीत्याह अनेन यथा तमस्ततस्थोमिति ध्वनिरभूत् स वै गजाकार अनिर्वचनीया सैव माया जगद्बीजमित्याह सैव प्रकृतिरिति गणेश इति प्रधानमिति च मायाश बलमिति च एतस्माद्वै महत्तत्त्वमजायत ततः कराग्रेणाहङ्कारं सृष्टवान् स वै त्रिविधः सात्विको राजसस्तामसश्चेति सात्विके ज्ञानशक्तिः राजसी क्रियाशक्तिः तामसी द्रव्यशक्तिः तामस्याः पञ्चतन्मात्रा अजायन्त पञ्चभूतान्यजायन्त राजस्याः पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि पञ्चवायवश्चाजायन्त सात्विक्यादिशो वायुः सूर्यो वरुणोऽश्विनाविति ज्ञानेन्द्रियदेवता अग्निरेन्द्रो विष्णुः प्रजापतिर्मित्र इति कर्मेन्द्रियदेवताः इदमादिपुरुषरूपं परमात्मनः सूक्ष्मशरीरमिदमेवोच्यते अथ द्वितीयं पञ्चतन्मात्रा पञ्चसूक्ष्मभूतान्युपादाय पञ्चीकरणे कृते पञ्चमहाभूतान्यजायन्त द्वितीयम् पञ्चमहाभूतान्यजायन्त अवशिष्टानां पञ्चाशानां कल्पारम्भसमये भूतविभागे चैतन्यप्रवेशादहमित्यभिमानः तस्मादादिगणेशो भवानुच्यते ततो वै भूतेभ्यश्चतुर्दशलोक अजायेरन्
तदन्तर्गतजीवराशयः स्थूलशरीरैः सह विराडित्युच्यते इति द्वितीयम्। राजसो ब्रह्मा सात्विको विष्णुस्तामसो वैवहरः त्रयम् मिलित्वा परस्परमुवाच अहमेव सर्वस्येष इति। ततो वै असहमानास्थोर्ध्वं जग्मुः तत्र न किञ्चिददृशुः तद्दृशुः। ततश्चादः प्रदेशे दशदिक्षु भ्रमन्तो न किञ्चित् पश्यन्ति स्म। ततो वै ध्यानस्थिता अभूवन्। ततश्च हृद्देशे महान्तं पुरुषं गजवक्त्रमसङ्ख्यशीर्षमसङ्ख्यपादमनन्तकरं तेजसा व्याप्ताखिललोकं ब्रह्ममूर्धानं दिक्श्रवणं ब्रह्माण्डगण्डं चिद्वोमतालुकं सत्यजननं च जगदुत्पत्त्यपायोन्मेषनिमेषं सोमार्काग्निनेत्रं पर्वतेशरथम् पुण्योष्टकं ग्रहोडुदशनं भारतीजिह्वं चक्रघ्राणं कुलगोत्रांशं सोमेन कण्ठं हरशिरोरुहं सरिन्नदभुजमुरगाङ्गुलिक मृक्षनखां एवृत्कामाकाशनाभिकं सागरोदरं महीकटीदेशं पुष्टिलिङ्गकं पर्वतेशोरुं दस्रजानुकं झठरान्तः स्थितयक्षगन्धर्व रक्षकेन्नर अमानुषं पातालजङ्गकं मुनिचरणं कालाङ्गुष्ठकं तारकाजाललाङ्गुलं दृष्ट्वा स्तुवन्ति स्म। यतो वा इमानि भूतानि जायन्ते यतोऽग्निः पृथिव्यप्तेजो वायुर्कत्वायुर्यत्कराग्राद् ब्रह्म विष्णुरुद्र अजायन्त। यतो वै समुद्राः सरितः पर्वताश्च यतो वै चराचरमिति सवनात् प्रसन्नो भूत्वा वाचाहं सर्वस्येषु मत्तः सर्वाणि भूतानि मत्तः सर्वं चराचरं भवन्तो वैनमद्भिन्ना गुणा मे वैन संशयः। गुणेशं मां हृदि सञ्चिन्त्य राजसत्वं जगत्कुरु सात्विकं त्वं पालय तामसत्वं हरेत्युक्तान्तर्हितः स वै गणेशः सर्वात्मा विज्ञेयः सर्वदेवात्मा वै स एकः। एवं वेद स गणेशो भवति इत्युपनिषत्। इति गणेशोत्तरतापिन्युपनिषत्सु चतुर्थोपनिषत् सम्पूर्णम्। ॐ देवाः वै रुद्रमब्रुवन् कथमेतस्योपसानं सहोवाच रुद्रो गणको निस्तृग्राय गायत्रे ते गणपतेरेनं मन्त्रराजमन्योन्याभावात् प्रणवस्वरूपस्यास्य परमात्मनो अज्ञानि जानीते स जानाति सोऽमृतत्वं च गच्छति। यो अधीते स सर्वं तरति अयेनं मन्त्रराजं गणपतेः सर्वदं नित्यं जपति सोऽग्निं संभयति स उदकं संभयति स वायुं संभयति स सूर्यं संभयति स सर्वान् देवान् संभयति स विषं संभयति
स सर्वोपद्रवान् स्तम्भयति नित्योपनिषत् येनं मन्त्रराजं नित्यमधीते स विघ्नानाकर्षयति देवान् यक्षान् रोगान् ग्रहान् मनुष्यान् सर्वानाकर्षयति स भूर्लोकं जयति स भुवर्लोकं जयति स स्वर्गलोकं स महर्लोकं स जनोलोकं स तपोलोकं स सत्यलोकं स सप्तलोकं स सर्वलोकं जयति अग्निष्ठोमेन यजते सोऽत्यग्निष्ठोमेन स उक्तेन स षोडशीयेन स वाजपेयेन सोऽतिरात्रेण सोक्तोर्यामेण स सर्वैः क्रतुभिर्यजते येनं मन्त्रराजं वैघ्नराजं नित्यमधीते स ऋतोऽधीते स युजूंस्यधीते स सामान्यधीते सोऽधर्वणमधीते सोऽङ्गिरसमधीते स शाखा अधीते स पुराणान्यधीते स कल्पानधीते स गाधा अधीते स नाराशंसीरधीते स प्रणवमधीते येनं मन्त्रराजं गानेशं वेद स सर्वं वेद स सर्वं वेद स वेदसमः स मुनिसमः स नागमसमः स सूर्यसमः सोऽग्निसम इति उपनीतैकाधिकशतं गृहस्थैकाधिकशतं वानप्रस्थकाधिकशतं रुद्रजापकसमं यतीनामेकाधिकशतमध्वधर्वशिरः शिखाध्यापकसमं रुद्रजापकैकाधिकशतमधर्वशिरः शिखाध्यापकैकाधिकशतं गाणेशतापनीयोपनिषदध्यापकसमं मन्त्रराजजापकस्य यत्र रविशोभौ न तपतो यत्र वायुर्नक्षत्राणि न वाति भान्ति यत्राग्निर्मृत्युर्न दहति प्रविशति यत्र मोहो न दुःखं सदानन्दं परानन्दं समं शाश्वतं सदाशिवं परं ब्रह्मादिवन्दितं योगिध्येयं परमं पदं चिन्मात्रं ब्रह्मणस्पतिमेकाक्षरमेवं परमात्मानं बाह्यन्ते लब्धांशं हृदि समावेश्य किञ्चिज्जप्ता ततो न जपो न माला नासनं नाध्यानावाहनादि स्वयमवतीर्णो ह्ययमात्मा ब्रह्मसोऽहमात्मा चतुष्पात् बहिःप्रज्ञः प्रविवेक्तभुक्तैजसः यत्र सुप्तो न कञ्चन कामं कामयते न कञ्चन स्वप्नां पश्यति तत्तु सुप्तां तत्रैकीभूतः प्रज्ञानघन एवानन्दभुक् चेतोमुखः प्राज्ञः एष सर्वेश्वरः सर्वान्तर्यामी एष योनिः सर्वभूतानां न बहिःप्रज्ञं अन्तःप्रज्ञं नोभयतः प्रज्ञं न प्रज्ञानघनमव्यपदेश्यमव्यवहार्यमग्राह्य अलक्षणमचिन्त्यमैकात्मप्रत्ययसारं प्रपञ्चोपशमं शिवमद्वैतमेवं चतुष्पादं ध्यायन् स एवात्मा भवति स आत्मा विज्ञेयः सदोज्ज्वलो विद्या तत्कार्यशीलः स्वात्मबन्धरहितो द्वैतरहितो निरस्ता विद्या तमो मोहाहङ्कारप्रधानमहमेव सर्वमिति सम्भाव्य विघ्नराज
ब्रह्मण्यमृते तेजोमये परञ्ज्योतिर्मये सदानन्दमये स्वप्रकाशे सदोदिते नित्ये शुद्धे मुक्ते ज्ञेश्वरे परे ब्रह्मणि रमते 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 य एवं गणेशतापनीयोपनिषदं वेद स संसारं तरति घोरं तरति दुःखं तरति विघ्नांस्तरति महोपसर्गं तरति आनन्दो भवति स नित्यो भवति स शुद्धो भवति स मुक्तो भवति स स्वप्रकाशो भवति ईश्वरो भवति स मुख्यो भवति स वैश्वानरो भवति स तैजसो भवति स प्रज्ञा भवति प्रज्ञो प्राज्ञो भवति स साक्षी भवति स एव भवति स सर्वो भवति स सर्वो भवतीति इत्युपनिषत्। ॐ सहना भवतु इति श्रीगणेशोत्तरदापिन्युपनिषत्सु पञ्चमोपनिषत् सम्पूर्णम्। अध ॐ अधोवाच भगवती गौरी हवै रुद्रमेतस्य मन्त्रराजस्यानुष्ठानविधिं मे ब्रूहीति सहोवाच रुद्रो विधिं लब्धांशं गुरुदेवतयोरालभ्य मनसा पुष्पं निवेद्योपक्रम्य भूतोत्सारणमासन बन्धाध्यात्मरक्षासु नियमभूतशुद्धि प्राणस्थापन प्रणवावर्तन मातृपूजनानन्तर्मातृकान्तर्यागादि सम्पाद्यात्र केचन समन्त्रं मूलवैदिककल्पैरुपक्रमं ग्रहणसमर्पणनिवेदनानि बाह्ये अन्यथेति महाढ्यं शङ्खं त्रिपाद्योर्गन्धादिना पूजितयोः स्थाप्य पात्रासादनं दक्षिणोपक्रमेण आदाध्याचमन मधुपर्क पुनराचमन निवेदन पात्राणि संस्थासु यथोपदिष्टं चतुर्भोः पर्वणि संस्थासु यथाविधि स्थाप्य निवेदने प्रक्षालनमेव ततोर्वाक् पञ्चामृतपात्राणि रिक्तं च मूलेनालभ्य निवेदिन्याभ्योदकेनात्मानं पात्राणि संभारं च प्रोक्ष्य पात्रातिरिक्तानि महाभ्योदकेन सर्वनिवेदनं करशुद्धिं मूलासु नियमं यथोक्तर्षिच्छन्धो दैवतं स्मृत्वा विनियोगश्च नित्ये पूजाङ्गो जपो जपाङ्गा पूजा जप इत्यज्ञुष्टव्यापकस्वान्ताष्टाङ्ग दण्डिमुण्डिन्यासादि कृत्वा मुखमवेक्ष्यात्मानं देवरूपिणं सम्भाव्यमूर्ध्नि पुष्पं दत्वा पीठं सम्पूज्यासनं दत्वा ऋष्यादि कृत्वा ध्यात्वा हृदयाम्भोजे योगिनोऽत्र जपन्ति स्वान्ताम्भोजाद्देवमावाह्य मुद्रां दर्शयित्वा देवस्य सकलीकरणाङ्गुष्ठहृदयात्पिन्यास्वान्ते मुद्रां निवेद्य पात्राणि च मूलेन दत्त्वा रिक्ते पञ्चामृतं संयोज्य तेन पञ्चवारं सकृद्वाभिषिच्य नित्येन सन्तप्य कल्पस्तवनादिपुरुषसूक्तरुद्राध्याय घोषशान्त्यादिना मूलेन चाभिषिच्य सर्वपूजां निवेद्य दीपं त्रिभ्राम्य सव्येनाप्लाव्य महानैवेद्य ईशावरणान्युपसंहृत्य दर्शयेत्।
आम्बूलान्ते किञ्चिन्मूलमावत्य पुनर्धूपादित्रयवट्यादिनिवेद्य मुद्राः अर्वोपचारस्य दर्शयित्वा निवेदनमिदमासनं नमः आद्येयेषोऽद्यः स्वाहेति दक्षिणकरेर्घ्येसिदं पथेति पुरस्त्रिके मुखे नम इति स्वानेशेषगन्धो नमोक्षतेषु ॐ पुष्पाणि नमः पुष्पेष्वेषधूपो दीपो नमो धूपदीपयोः समर्पयामीति नैवेद्यफलताम्बूलेषु निवेदयामि नमो हिरण्येयेष पुष्पाञ्जलिर्नम इति मालायामिति परमं रहस्यमप्रकाश्यं बीजं य एवं वेद स सर्वं वेद वर्णार्धं लब्धांशेन मन्त्रार्धेन च पीतावरणदेवतावधानेन वा जपति स जपति बोख्यां लब्धांशमासनं मृदुलां भुक्तरिक्तवासः कौसुम्भमाङ्गुस्थ रक्तकम्बलचित्रं मृगव्याघ्रादिनं वा यथोक्तमुक्तान्यतरैः रासनान्तरयोजना स्फटिककमल भद्राक्षमणिमुक्ता प्रवालरुद्राक्ष कुशग्रन्थिषु वा जपति सपस जपति कुशमयी नित्याक्षानलं चन्दनालेपो धूपेनाभिमन्त्र्य प्रोधगभिमन्त्रणं सद्यो जातैः पञ्चभिः प्राणस्थापनजीवनतर्पणगुप्तानि च स्वमूले गुह्यं वामेन कृशेन्न दर्शयेत् एवं श्रावणे पवित्रेण मधौदमनेन जपमालया महानवम्यां तापस्यां चतुर्भ्यां तिललड्डुकैः सप्तम्यां शीतलचन्दनेन शिवरात्र्यां बिलदलमालयान्यस्मिन् पर्वणि महत्यार्चयन्ति तेऽर्चयन्ति मोदकपृदुकलाजसक्तु सलाजसक्तुरम्भाफलेषु नारिकेलापूपानन्यानि च आहुतिर्भिर्जुहोति जपश्च प्राक्प्रवणे होमो अन्यथोपास्य एवं यः करोति सोऽमृतत्वं वेन्धति स प्रतिष्ठां प्राप्नोति मुक्तिं विन्दति भुक्तिं भुनक्ति वाचं वदति यशो लभते एदां रहस्यां यो जानाति स जानाति योऽधीतोऽधीते सोऽधीते स आनन्दो भवति स नित्यो भवति स विशुद्धो भवति स मुक्तो भवति स प्रकाशो भवति स दयावान् भवति ज्ञानवान् भवत्यानन्दवान् भवति विज्ञानवान् भवति विज्ञानानन्दो भवति ओमृतत्वं भवत्यामृतत्वं भवतीति ॐ सहनावतिः शान्तिः इति गणेशोत्तरतापिन्युपनिषत्सु षष्ठोपनिषत् सम्पूर्णम् इत्याधर्वणीया गणेशतापिन्युपनिषत् समाप्तः। ॐ गं गं गणपतये नमः। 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 ॐ सुमुखाय नमः। एकदन्ताय नमः। कपिलाय नमः। गजकर्णिकाय नमः। लम्बोदराय नमः। ॐ चिन्तामणि गणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः।
वरवरद सर्वजनं मे वशमानय स्वाहा लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 स्वस्ति।